ॐ विश्वं विष्णुर्वषट्कारो भूतभव्यभवत्प्रभुः भूतकृद्भूतभृद्भावो भूतात्मा भूतभावनः पूतात्मा परमात्मा च मुक्तानां परमा गतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञो अक्षर एव च योगो योगविदां नेता प्रधानपुरुषेश्वरः नारसिंहवपुः श्रीमान् केशवः पुरुषोत्तमः सर्वः शर्वः शिवः स्थानोर्भूतादिर्निधिरव्ययः संभवो भावनो भर्ता प्रभवः प्रभुरीश्वरः स्वयंभूः शम्भुरादित्यः पुष्कराक्षो महास्वनः अनादिनिधनो धाता विधाता धातुरुत्तमः अप्रमेयो हृषिकेशा पद्मनाभो अमरप्रभुः विश्वकर्मा मनुस्त्वष्टा स्थविष्ठः स्थविरो ध्रुवः अग्राह्यः शाश्वत कृष्णो लोहिताक्षः प्रतर्दनः प्रभूतस्त्रिककुब्धामा पवित्रं मङ्गलं परम् ईशानः प्राणदः प्राणो ज्येष्ठः श्रेष्ठः प्रजापतिः हिरण्यगर्भो भूगर्भो माधवो मधुसूदनः ईश्वरो विक्रमी धन्वी मेधावी विक्रमः क्रमः अनुत्तमो दुराधर्षः कृतज्ञः कृतिरात्मवान् सुरेशः शरणं शर्म विश्वरेताश्प्रजा भवः अहः संवत्सरो व्यालः प्रत्ययः सर्वदर्शनः अजः सर्वेश्वरः सिद्धः सिद्धिः सर्वादिरच्युतः वृषा कपिरमे यात्मा सर्वयोगविनिः श्रुतः वसुः वसुमना सत्यः समात्मा सम्मितः समः अमोघः पुण्डरीकाक्षो वृषकर्मा वृषाकृतिः रुद्रो बहुशिरा बभ्रूर्विश्वयोनिशुचिश्रवाः अमृतः शाश्वतः स्थाणुर्वरारोहो महातपाः सर्वगः सर्वविद्भानुर्विश्वक्सेनो जनार्दनः वेदो वेदविदव्यङ्गो वेदाङ्गो वेदवित्कविः लोकाध्यक्षः सुराध्यक्षः धर्माध्यक्षः कृताकृतः चतुरात्मा चतुर्व्यूहश्च चतुर्दंष्ट्रश्चतुर्भुजः भ्राजिष्णुर्भोजनं भोक्ता सहिष्णुर्जगदादिजः अनघविजयो जेता विश्वयोनिर्पुनर्वसुः उपेन्द्रो वामना प्रांशुरमोघः शुचिरोर्जितः अतीन्द्रः सङ्ग्रहः सर्गो धृतात्मा नियमो यमः वेद्यो वैद्यः सदा योगी वीरः माधवो मधुः अतीन्द्रियो महामायो महोत्साहो महाबलः महाबुद्धिर्महावीर्यो महाशक्तिर्महाद्युतिः अनिर्देशवपुः श्रीमान् अमेयात्मा महादृधृक् महेश्वासो महीभर्ता श्रीनिवासः सतां गतिः अनिरुद्धः सुरानन्दो गोविन्दो गोविदाम्पतिः मरीचिर्दमनो हंसः सुपर्णो भुजगोत्तमः हिरण्यनाभः सुतपास् पद्मनाभः प्रजापतिः अमृत्युः सर्वदृक् सिंहः सन्धाता सन्धिमान् स्थिरः अजो दुर्मर्षणः शास्ता विश्रुतात्मा सुरारिहः गुरुः गुरुतमो धामा सत्यः सत्यपराक्रमः निमिषः अनिमिषः स्रग्वी वाचस्पतिरुदारधीः अग्रणीर्ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमूर्धा विश्वात्मा सहस्राक्षः सहस्रपात् आवर्तनो निवृत्तात्मा संवृता संप्रमर्दनः अहः संवर्तको वह्निरनिलः धरणिधरः सुप्रसादः प्रसन्नात्मा विश्वधृग् विश्वभुग् विभुः सत्कर्ता सत्कृता साधुस्जह्नुर्नारायणो नरः असंख्येयो अप्रमेयात्मा विशिष्टाशिष्टकृच्छुचिः सिद्धार्थः सिद्धसङ्कल्पः सिद्धिद्धः सिद्धिसाधनः वृषा हि वृषभो विष्णुः वृषपर्वा वृषोदरः वर्धनो वर्धमानश्च विविक्तः श्रुतिसागरः सुभुजो दुर्धरो वाग्मी महेन्द्रो वसुदो वसुः नैकरूपो बृहद्रूपो क्षितिविष्टप्रकाशनः ओजस्तेजोद्युतिर्धरः प्रकाशात्मा प्रतापनः रुद्धः स्पष्टाक्षरः मन्त्रः चन्द्रांशुः भास्करद्युतिः अमृतांशुरुद्भवो भानुः शशबिन्दुः सुरेश्वरः औषधं जगतः सेतुः सत्यधर्मपराक्रमः भूतभव्यभवद्नाथः पवनः पावनो अनमः कामः कामकृत्कान्तः कामः कामप्रदः प्रभुः युगादिकृद् युगावर्तो नैकमायो महाशनः अदृश्यव्यक्तरूपश्च सहस्रजिदनन्तजित् इष्टो विशिष्टाशिष्टेष्टः शिखण्डी नहुषो वृषः क्रोधः क्रोधकृत्कर्ता विश्वबाहुर्महीधरः अच्युतः प्रथितात् प्राणदः वासवानुजः अपां निध्यदृष्ठानमप्रमत्ता प्रतिष्ठितः स्कन्धा स्कन्दधरो धुर्यो वरदा वायुवाहनः वासुदेवो बृहद्भानुरादिदेवः पुरन्दरः
अशोकस्तारणस्तारा शूरः शौरिर्जनेश्वरः अनुकूलः शतावर्तः पद्मी पद्मनिभेक्षणः पद्मनाभो अरविन्दाक्षः पद्मगर्भः शरीरभृत् महर्धिर्धृद्धात्मा महाक्षो गरुडध्वजः अतुलः शरभः भीमः समयज्ञ हविर्हरिः सर्वलक्षणलक्षण्यो लक्ष्मीवान् समितिञ्जयः विक्षरो रोहितो मार्गो हेतुर्दामोदरः सहः महीधरः महाभागः वेगवानमिताशनः उद्भवाक्षोभनो देवः श्रीगर्भः परमेश्वरः करणं कारणं कर्ता विकर्ता गहनो गुहः व्यवसायः व्यवस्थानः संस्थानः स्थानदो ध्रुवः परर्धी परमस्पष्टः तुष्टा पुष्टः शुभेक्षणः रामो विरामो विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतां श्रेष्ठा धर्मो धर्मविदुत्तमः वैकुण्ठः पुरुषः प्राणदाः प्रणवः पृथुः हिरण्यगर्भः शत्रुघ्ना व्याप्तो वायु अधोक्षजः ऋतुः सुदर्शनः कालः परमेष्टि परिग्रहः उग्रः संवत्सरः दक्षः विश्रामो विश्वदक्षिणः विस्तारस्थावरः स्थाणो प्रमाणं बीजम् अव्ययम् अर्थो अनर्थो महाकोशो महाभोगो महाधनः अनिर्विण्णः स्थविष्टो भूर्धर्मयोपो महामखः नक्षत्रनेमि नक्षत्री क्षमः क्षामः समीहनः यज्ञः इज्जो महेज्जस्य क्रतु सत्रं सतां गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञः ज्ञानमुत्तमं सुव्रतः सुमुखः सूक्ष्मा सुघोषा सुखदः सुहृत् मनोजवाजित क्रोधा वीरबाहु विदारणः स्वापना स्ववशा व्यापी नैकात्मा नैककर्मकृत वत्सरा वत्सला वत्सी रत्नगर्भा धनेश्वरः धर्मगुप्त धर्मकृत धर्मी सदसच्चरमक्षरम् अविज्ञाता सहस्रांशु विधाता कृतलक्षणः गभीस्तिनेमि सत्वस्था सिंहो भूतमहेश्वरः आदिदेवो महादेवो देवेशो देवभृद्गुरुः उत्तरो गोपतिर्गोप्ता ज्ञानगम्यो पुरातनः शरीरभूतभृद्भोक्ता कपीन्द्रो भूरि दक्षिणः सोमपोमृतपः सोमः पुरुजित् पुरुषसत्तमः विनयो जयो सत्यसन्धो दाशार्हा सात्वतां पतिः जीवो विनयिता साक्षी मुकुन्दो अमित विक्रमः अम्भोनिधिरनन्तात्मा महोदधिशयो अन्तकः अजो महर्हा स्वाभाव्यो जितामित्र प्रमोदनः आनन्दो नन्दनो नन्दा सत्यधर्माप्तर्विक्रमः महर्षि कपिलाचार्य कृतन्य मेदिनीपतिः त्रिपदास्त्रिदशाध्यक्षः महाशृङ्गो कृतान्तकृत महावराहो गोविन्दो सुषेणा कनकाङ्गदी गुह्यो गभीरो गहनो गुप्तशक्र गदाधरः वेधास्वाङ्गो अजित कृष्णो दृढो संकर्षणोच्युतः वरुणो वारुणो वृक्षा पुष्कराक्षो महामनः भगवान् भगः नन्दी वनमाली हलायुधः आदित्य ज्योतिरादित्य सहिष्णुर्गति सत्तमः सुधन्वाखम्ब परशुर्दारुणो द्रविणप्रदः दिविस्पृक् सर्वदृग्व्यासा वाचस्पतिरयो निजः त्रिसामा सामगः साम निर्वाणं भेषजं भिषक संन्यासकृत क्षमा शांता निष्ठा शांति परायणम शुभांगा शांतिदा स्रष्टा कुमुदो कुवलयेशः गोहितो गोपतिर्गुप्ता वृषभाक्षो वृषप्रियः अनविवर्ति निवृत्तात्मा संक्षिप्ता क्षेमकृ शिवः श्रीवत्सवक्षा श्रीवासा श्रीपता श्रीमतां वरः श्रीधरा श्रीकरा श्रेयः श्रीमान् लोकत्रयाश्रयः स्वक्षा स्वांगा शतानंदो नंदिर्ज्योतिर्गणेश्वरः विजितात्मा विधेयात्मा सत्कीर्तिः छिन्न संशयः उदीर्णः सर्वतः चक्षुरनिशा शाश्वत स्थिरः भूषयो भूषणो भूतिर्विशोको शोकनाशनः अर्चिष्मान् अर्चिता कुंभो विशुद्धात्मा विशोधनः अनिरुद्धर प्रतिरथा प्रद्युम्न अमित विक्रमः कालनेमि निघ्ना वीरा शौरी शौरी जनेश्वरः त्रिलोकात्मा त्रिलोकेशा केशवः केशिहा हरिः कामदेवः कामपालः कामी कांता कृता गमः अनिर्देशवपु विष्णुः वीरो अनंतो धनंजयः ब्रह्मण्यो ब्रह्मकृत ब्रह्मा ब्रह्म ब्रह्मविवर्धनः ब्रह्मविद् ब्राह्मणो ब्राह्मी ब्रह्मज्ञो ब्राह्मणप्रियः महाक्रमो महाकर्मा महातेजो महोरगः महाक्रतुर्महायाज्वो महायज्ञो महाहविः स्तव्यः स्तवप्रियः स्तोत्रं स्तुतिस्तोतारणप्रियः पूर्णः पूरयिता पुण्या पुण्यकीर्तिरणामयः मनोजवास्तीर्थकारा वसुरेता वसुप्रदः वसुप्रदो वासुदेवः वसुर्वसुमना हविः सद्गतिः सत्कृति सत्ता सद्भूतिः सत्परायणः शूरसेना यदुश्रेष्ठा सन्निवास सुयामुनः भूतावासो वासुदेवा सर्वासो निलयो अनलः दर्पः दर्पदो दृप्तो दुर्धरोऽथ पराजितः विश्वमूर्ति महामूर्ति दीप्तमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्ता शतमूर्ति शताननः एको नैका सवः कः किं यत्तत्पदमनुत्तमम् लोकबंधु लोकनाथो माधवो भक्तवत्सलः सुवर्णवर्णो हेमांगो वरांग चंदनांगदी वीरः विषमा शून्यो भृताशिरचलाश्चलः अमानी मानदो मान्यो लोकस्वामी त्रिलोकधृक् सुमेधा मेधजो धन्या सत्यमेधा धराधरः तेजो वृषो द्युतिधरा सर्वशस्त्र भ्रतांवरः प्रग्रहो निग्रहो व्यग्रो नैकशृंगो गदाग्रजः चतुर्मूर्तिः चतुर्बाहु चतुर्व्यूहश्चतुर्गतिः चतुरात्मा चतुर्व्यूहश्चतुर्दंष्ट्रः चतुर्भुजः समावर्तो अनिवृत्तात्मा दुर्जयो दुरतिक्रमः
दुर्लभो दुर्गमो दुर्गो दुरावासो दुरारिहः शुभांगो लोकसारंगो सुतुर्तुस्तंतुवर्धनः इंद्रकर्मा महाकर्मा कृतकर्मा कृतागमः उद्भवा सुंदरा सुंदरत्ननाभा सुलोचनः अर्को वाजसना श्रृंगी जयंतो सर्वविजयी सुवर्ण बिंदु रक्षोभ्या सर्ववागीश्वरा ईश्वरः महारदो महागर्तो महाभूतो महानिधिः कुमुदा कुंदरा कुंदा पर्जन्या पावनो अनिलः अमृतांशु अमृतवपुः सर्वज्ञः सर्वतोमुखः सुलभा सूरता सिद्धा शत्रुजी शत्रुतापनः नगरोद्धो उदुम्बरो अश्वत्था चाणुरांध्र निषुदनः सहस्रार्ची सप्तजिह्वा सप्तेधा सप्तवाहनः अमूर्ति रणवाचिन्त्यो भयकृत भयनाशनः अणुर्बृहत् कृशस्थूलो गुणभिन् निर्गुणो महान् अधृता स्वधृता स्वास्य प्राग्वंश वंशवर्धनः भारभृत कथितो योगी योगीश सर्वकामदः आश्रमः श्रमणा क्षामा सुपर्णो वायुवाहनः धनुर्धरो धनुर्वेदः दंडो दमयिता दमः अपराजितः सर्वसहो नियन्ता नियमो यमः सत्त्ववान् सात्विकः सत्यः सत्यधर्मपरायणः अभिप्रायः प्रियार्होर्हः प्रियकृत् प्रीतिवर्धनः विहाय सगतिर्ज्योतिः सुरुचिः हुतभुग्विभुः रविर्विरोचनः सूर्यः सविता रविलोचनः अनन्तो हुतभुग्भोक्ता सुखदो नैकजग्रजः अनिर्विण्णः सदामर्षि लोकाधिष्ठानमद्भुतः सनात्सनातनतमः कपिलः कपिरव्ययः स्वस्तिदः स्वस्तिकृत् स्वस्ति स्वस्तिभुक् स्वस्ति दक्षिणः हरौद्रः कुण्डलीचक्री विक्रम्युर्जितशासनः शब्दातिगः शब्दसहः शिशिरः शर्वरीकरः अक्रूरः पेशलो दक्षो दक्षिणः क्षमिणाम्बरः विद्वत्तमो वीतभयः पुण्यश्रवणकीर्तनः उत्तारणो दुष्कृतिः पुण्यो दुःस्वप्ननाशनः वीरः रक्षणः सन्तो जीवनः पर्यवस्थितः अनन्तरूपो अनन्तश्री जितमन्युर्भयातः चतुरश्रो गभीरात्मा विदिशो व्यादिशो दिशः अनादिर्भूर्भुवो लक्ष्मीः सुवीरो रुचिराङ्गदः जननो जनजन्मादिः भीमो भीमपराक्रमः आधारनिलयः धाता पुष्पहासः प्रजागरः ऊर्ध्वगः सत्पथाचारः प्राणदः प्रणवः पणः प्रमाणं प्राणनिलयः प्राणभृत् प्राणजीवनः तत्त्वं तत्त्वविदेकात्मा जन्म मृत्युजरातिगः भूर्भुवः स्वस्तरुस्तारः सविता प्रपितामहः यज्ञो यज्ञपतिर्यज्वा यज्ञाङ्गो यज्ञवाहनः यज्ञभृत्यज्ञकृत्यग्नि यज्ञभुग्यज्ञसाधनः यज्ञान्तकृत्यज्ञगुह्यं मन्नमन्नाद एव च आत्मयोनिः स्वयं जातः वैखानः सामगायनः देवकीमन्दनः स्रष्टा क्षितीशः पापनाशनः शङ्खभृत्नन्दकी चक्री शार्ङ्गधन्वा गदाधरः रथाङ्गपाणिरक्षोभ्यः सर्वप्रहरणायुधः सर्वप्रहरणायुध ॐ नम इति वनमाली गदी शार्ङ्गी शङ्खी चक्री च नन्दकी श्रीमान्नारायणो विष्णुर्वासुदेवोऽभिरक्षतु ॐ नमो नारायणाय।